पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्रीगुरुभ्यो नमः। हरि ओम्। उत्तमम् उत्तमम्। इदानीम् अहं स्क्रीन् शेर् करोमि। कः विषयः इत्युक्ते दिलीपः नन्दिन्याः रक्षणं करोति। अनन्तरम् एकस्मिन् दिने नन्दिन्याः उपरि एकः सिंहः आक्रमणं करोति। सिंहः शिवकिङ्करः कुम्भोदरः इति तस्य नाम। सः वदति यत् मम अङ्गणम् अत्र कोऽपि प्राणी आगच्छति चेत् तम् अहं खादामि। अनन्तरम् अहम् अत्र विद्यमानवृक्षस्य रक्षकः शिवेन अनन्तरं पार्वत्या च नियुक्तः इति सर्वं सः वदति। अनन्तरं एषः दिलीपः वदति न न कृपया त्यजतु। कारणं सः तस्य उपरि बाणं क्षिप्तुं प्रयत्नं कृतवान्, किन्तु हस्तः स्तब्धः जातः। एतत् सर्वं वयं पठितवन्तः। वार्तालापः प्रचलति। मध्ये श्लोकाः त्यक्ताः अपि भवन्ति। कारणं वयं पूर्णतया अत्र न पठामः। पूर्वस्मिन् श्लोके सिंह एव दिलीपम् उक्तवान्, अहम् अवगच्छामि, भवतः बहु अनुकम्पा अस्ति एतस्याः धेनोः उपरि, किन्तु भवान् स्वस्य देहं समर्पयति इति कारणात् भवतः मरणं भवति चेत् एका एव धेनुः रक्षिता भवति। भवान् तु सामान्यः न, चक्रवर्ती, अतः जनानां रक्षणं न भवति। अतः भवान् यत् वदति तद् विवेकरहितः इति सिंहः दिलीपम् उक्तवान्। इदानीं निशम्य इत्युक्ते श्रुत्वा, यावत्पर्यन्तं यत् सिंहेन उक्तं तत्सर्वं श्रुत्वा इदानीम् अस्मिन् श्लोके सः वदति, पुनः वदति कः दिलीपः। इदानीम् अहं श्लोकं पठामि। निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच देन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। एक टङ् ट्विस्टर् अस्ति, बृहत् समस्तपदं। पुनः अहम् एकवारं पठामि। निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच देन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। इदानीं पदविच्छेदं कुर्मः अथवा सन्धिविच्छेदं कुर्मः। निशम्य देवानुचरस्य समस्तपदं, वाचं मनुष्यदेवः समस्तपदं, पुनः अपि उवाच देन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। सन्धिविषये पश्यामः चेत् देव अनुचरस्य देवानुचरस्य सवर्णदीर्घसन्धिः, वाचं मनुष्य अत्र अनुस्वारसन्धिः, मनुष्यदेवः पुनरप्युवाच अत्र विसर्गस्य स्थाने उपद्मानीयः। अनन्तरं
तत् अध्यासित अत्र एक जस्त्वम् अस्ति यद्यपि समस्तपदं तत्र एक जस्त्वम् अस्ति कातरक्ष्य कातराक्ष्य अत्र सवर्ण दीर्घ अस्ति दीर्घसन्धिः अस्ति निरीक्ष्यमाण सुतराम् अत्र निरीक्ष्यमाणः विसर्गः अस्ति किन्तु सामान्यतया उच्चारणसमये विसर्गस्थाने सकारः श्रूयते सकार आदेशः भवति का परे एक सकारः अस्ति इति कारणात् दन्त्य अस्ति इति कारणात् विसर्गस्य स्थाने सकार आदेशः अस्ति अत्र विसर्गसन्धिः अपि अस्ति सुतरां दयालुः अत्र अनुस्वारसन्धिः अस्ति अस्तु इदानीम् अस्मिन् श्लोके कालिदासः किं वर्णयति इति पश्यामः निशम्य श्रुत्वा यत् सिंहेन उक्तं तत्सर्वं श्रुत्वा पूर्व श्लोके वयं दृष्टवन्तः सिंहेन किम् उक्तम् इति तद् निशम्य इत्युक्ते श्रुत्वा कस्य वाक्यं श्रुत्वा देवानुचरस्य वाचम् इत्युक्ते वाणी भाषणं श्रुत्वा देवानुचरः इत्युक्ते अत्र सिंहः कारणं सः किङ्करः देवस्य अनुचरः इत्युक्ते अत्र सेवकः अत्र किङ्करः शिवकिङ्करः कुम्भोदरः सिंहः अत्र सिंहस्य वाचं श्रुत्वा पुनः अपि उवाच पुनः उक्तवान् कः उक्तवान् मनुष्यदेवः उक्तवान् मनुष्यदेवः कः मनुष्याणां देवः मनुष्यदेवः नृपः दिलीपः उक्तवान् अतः प्रथमपङ्क्त्यां यत् उक्तमस्ति इत्युक्ते सिंहेन यत् उक्तं तद् श्रुत्वा नृपः दिलीपः पुनः अपि उक्तवान् पूर्वं सः उक्तवान् एव अनन्तरं सिंहः उक्तवान् तदनन्तरम् इदानीं प्रत्युत्तरं ददाति सर्वं श्रुत्वा सिंहस्य वाक्यं सर्वं श्रुत्वा दिलीपः पुनः वदति अनन्तरं किं वदति इति अग्रिमश्लोके एव वयं द्रष्टुं शक्नुमः अस्मिन् श्लोके किञ्चित् विवरणं ददाति मनुष्यदेवः कीदृशः सः दयालुः अनन्तरं सुतरां दयालुः अत्यन्तं दयालुः इदानीं सः कीदृशम् अस्ति इत्युक्ते धेनुः इदानीं धेनुविषये किञ्चित् पश्यामः धेनोः उपरि इदानीं सिंहः अस्ति आक्रमणं सिंहेन कृतमस्ति अतः तादृशी धेनुः यस्याः उपरि एक सिंहः आक्रमणं कुर्वन् अस्ति तेन कारणेन सा धेनुः अत्यन्तं भीता अस्ति तस्याः भीतिकारणात् नेत्रद्वयोः कम्पनं भवति यदा भीतिः भवति चेत् चञ्चलं भवति एव किल तादृशी धेनुः दिलीपं पश्यति तस्याः नेत्रद्वयमपि भीत्या कम्पनं करोति सा अत्यन्तं भीत्या तत्र तिष्ठति धेनुः सा धेनुः दिलीपं पश्यति तां दृष्ट्वा दिलीपः अत्यन्तं करुणामयः जातः तस्याः रक्षणं करणीयम् इदानीम् इति तस्य दृढचिन्तनम् आगतम् इति कविः अत्र वर्णयति निशम्य इत्युक्ते श्रुत्वा देवानुचरस्य किङ्करस्य सिंहस्य वाचं वाणीं कः श्रुत्वा मनुष्यदेवः इत्युक्ते अत्र राजा दिलीपः पुनः अपि उवाच पुनः उक्तवान् किम् उक्तवान् अस्मिन् श्लोके न उक्तमस्ति किन्तु किञ्चित् कवि वर्णयति मनुष्यदेवः इदानीं
कीदृशः सः दयालुः सुतरां दयालुः बहु अधिकं दयालुः नितरां दयालुः अनन्तरं धेनुविषये अपि वदति धेनु इदानीं कीदृशस्थितिमध्ये अस्ति तद् कातर अक्ष्य कातर इत्युक्ते भीतिकारणात् कम्पनं भवति तादृश अक्षिद्वयम् अक्षि इत्युक्ते नेत्रद्वयमपि भीत्या कम्पनं सा दिलीपं पश्यन्ती अस्ति अतः दिलीपः निरीक्ष्यमाणः अस्ति निरीक्ष्यमाणः कस्य विशेषणं दिलीपस्य विशेषणं सः कीदृशः धेन्वा निरीक्ष्यमाणः अस्ति कीदृशी धेनु बीता धेनु तादृशीं नन्दिनीं सः पश्यन् अस्ति अतः तस्य मनसि अनुकंपा कृपा सर्वं बहु अधिकम् उत्पन्ना जाता इति अत्र कविः वर्णयति अत्र किमपि सन्देहः अस्ति वा अस्तु इदानीं पुस्तके दत्तम् अन्वयं पठामः अनन्तरं प्रतिपदार्थविषये अपि मया यत् उट्टङ्कितं तदपि पश्यामः अन्वयः देवानुचरस्य वाचं निशम्य मनुष्यदेवः तदध्यासितकातराक्ष्या धेन्वा निरीक्ष्यमाणः सुतरां दयालुः सन् पुनरपि उवाच निशम्य श्रुत्वा शम् धातु नी उपसर्गः नी शम् प्लस ल्यप् ल्यबन्तम् इति कारणात् अव्ययम् निशम्य उवाच उवाच इति उक्तवान् अवदत् मनुष्यदेवः मनुष्याणां देवः मनुष्यदेवः नृपः दिलीपः पुनरपि अगैन् भूयः वाचम् इत्युक्ते वचनं वाक्यं वाणी वाच् प्रातिपदिकं वाचम् देवानुचरस्य शिवकिङ्करस्य देवानाम् अनुचरः अथवा देवस्य अनुचरः अत्र शिवः एव इति कारणात् देवस्य अनुचरः इति विग्रहं भवति देवस्य अनुचरः किङ्करः कुम्भोदरस्य निरीक्ष्यमाणः वीक्ष्यमाणः अत्र निरीक्ष्य यकारः श्रूयते तत्र कर्मणि प्रयोगः इति वयं जानीमः माणः इत्युक्ते शानच् निरीक्ष्यमाणः निरीक्ष्यमाणः कर्तरि प्रयोगे भवति शानच् निरीक्ष्यमाणः बीइंग सीन by नंदिनी निरीक्ष्यमाणः तद् तद् अध्यासित कातराक्ष्य तदध्यासित कातराक्षी मीनाक्षी इव कातराक्षी मीनाक्षी कामाक्षी तद् अध्यासित कातराक्षी तया यानी सर्वं नन्दिन्याः विषये कविः वदति कीदृश स्थितिमध्ये सा इदानीम् अस्ति इति नन्दिनी सिंहस्य आक्रमणेन प्रस्थनेत्रया अथवा भीतनेत्रया नन्दिनी दिलीपं पश्यति कातरः अनस्टेबिलिटी तुडिक्कुम तमिळ् भाषायां कण्णु तुडिक्किरतु तादृशं तदेव कातरः कातराक्षी सुतराम् अत्यन्तं बहु इति अर्थे अत्यन्तं दयालुः दयालुः इति कृपालुः करुणामयः कारुणिकः कृदन्त शब्दः दये प्लस आलुच् इति एकः प्रत्ययः कृत् प्रत्ययः अतः दयालुः अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु नो चेत् पुस्तके दत्तं तात्पर्यम् एकवारं पठामः तात्पर्यं सिंहस्य वचनं राजा श्रुतवान्
तदा सिंहेन आक्रान्ता धेनुः भीता आसीत्। सा दिलीपं दैन्येन अपश्यत्, दीनभावेन। ततः नृपः अतीव दयालुः अभवत्। अतः पुनरपि सिंहम् उद्दिश्य उक्तवान्, दिलीपः उक्तवान्। अन्वयरचनां कुर्मः। अत्र क्रियापदमस्ति उवाच। कः उवाच? मनुष्यदेवः उवाच। मनुष्यदेव इत्युक्ते अत्र राजा दिलीपः। कीदृशः सन्? दयालुः सन्। कथं भूतः दयालुः सन्? सुतराम्, अत्यन्तम्, अधिकं, बहु अधिकम् इति अर्थे। पुनः कीदृशः सन्? निरीक्ष्यमाणः सन्। कया निरीक्ष्यमाणः? धेन्वा। कीदृश्या धेन्वा? तदध्यासितकातराक्ष्या। तद् अध्यासितकातराक्ष्या। पृथक् कृत्वा उच्चारणं कुर्मः चेत् किमपि कष्टं न भवति। तद् अध्यासित। अध्यासित इत्युक्ते तस्याः उपरि कोऽपि उपविशति इति आसनम् आदातु। तद् अध्यासित, तस्याः उपरि अस्ति सिंहः। कातर, तेन कारणेन भीता। अनन्तरम् अक्षि, अक्ष्या, भीत नेत्राभ्याम् इति अर्थे भवति अत्र। तदध्यासित कातराक्ष्या। कातराक्षी तृतीय एकवचनं कातराक्ष्या भवति। अनन्तरं कीदृश्यादेन्वा तदध्यासितकातराक्ष्यादेन्वा। किं कृत्वा उवाच? निशम्य उवाच। कान् निशम्य? वाचं निशम्य। कस्य वाचं? देवानुचरस्य। कथम् उवाच? पुनरपि उवाच। अतः पुनरपि देवानुचरस्य वाचं निशम्य तदध्यासितकातराक्ष्यादेन्वा निरीक्ष्यमाणः दयालुः मनुष्यदेवः उवाच, उक्तवान्। पदविश्लेषणम् एकैकपदस्य विषये पश्यामः। निशम्य अव्ययं, कारणं लेप् लेप् अव्ययं भवति। नी प्लस् शम् प्लस् लेप्, निशम्य। अनन्तरं देवानुचरस्य, देवानुचर शब्दः अकारान्तः पुल्लिङ्गः, देवानुचर शब्दः षष्ठी एकवचनं। वाचं, वाच् शब्दः चकारान्तः स्त्रीलिङ्गः, वाच् शब्दः द्वितीय विभक्ति एकवचनम्। अनन्तरं मनुष्यदेवः अकारान्तः पुल्लिङ्गः मनुष्यदेव शब्दः प्रथमा विभक्ति एकवचनम्। पुनः अव्ययम्, अपि अव्ययम्। उवाच, उवाच पुनः वच् धातुः एव। लिट्, लिट् इत्युक्ते भूतकालं। लिट् परस्मैपदी प्रथमपुरुष एकवचनम्। अनन्तरं धेन्वा, धेनुः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः तृतीय एकवचनम्। तद्यासितकातराक्ष्या, अत्र प्रातिपदिकं तदध्यासितकातराक्षी इति प्रातिपदिकं भवति। इति समस्तपदम्। अतः ईकारान्तः तदध्यासितकातराक्षी शब्दः स्त्रीलिङ्गः तृतीय विभक्ति एकवचनम्। एतद् नन्दिन्याः विशेषणम्, अतः स्त्रीलिङ्गे एव भवति। अनन्तरं निरीक्ष्यमाणः, निरीक्ष्यमाणः
नृपस्य दिलीपस्य विशेषणम् अतः पुल्लिङ्गशब्दः भवति। अकारान्तः पुल्लिङ्गः निरीक्ष्यमाणशब्दः प्रथमाविभक्ति एकवचनं सुतराम् अव्ययम्। दयालुः उकारान्तः पुल्लिङ्गः दयालुशब्दः प्रथमाविभक्ति एकवचनम्। अत्र किमपि सन्देहः अस्ति वा? समासविषये पठामः। देवानुचरस्य देवस्य अनुचरः देवानुचरः षष्ठी तत्पुरुषः अनन्तरं कमा कृत्वा तस्य देवानुचरस्य। मनुष्यदेवः मनुष्याणां देवः मनुष्यदेवः षष्ठी तत्पुरुषः। तदध्यासितकातराक्ष तेन अध्यासितम् अध्यासितम् इत्युक्ते आक्रमणं कृतम् इत्यर्थे। तेन अध्यासितं तदध्यासितं तृतीया तत्पुरुषः। तदध्यासितेन कातरे किमर्थं कातरे कातरे द्विवचनं कातरं कातरे कातराणि अतः द्विवचनप्रयोगः कृतः अस्ति। तद्यासितेन कातरे तद्यासित कातरे द्विवचनं तदपि तृतीया तत्पुरुषः। तद्यासित कातरे अक्षिणी यस्याः सा इदानीम् एतद् कुत्र अन्वेति नन्दिनीम् अन्वेति। अतः तदध्यासित कातरे अक्षिणी अक्षिणी द्विवचनं यस्याः सा तद्यासित कातराक्षि। तृतीया विभक्ति एकवचनं सूचयितुं तदध्यासितकातराक्ष्या इति रूपं मिलति। अत्र किमपि सन्देहः अस्ति वा? अक्षि अक्षिणी अक्षीणि इति भवति नपुंसकलिङ्गपदं। नेत्रम् इति अर्थे एव। अक्षिणी अत्र द्विवचने अस्ति। कारणं धेन्वाः नेत्रद्वयम् अस्ति इति कारणात् द्विवचनम्। अस्तु, अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् अत्र पश्यामः। अत्र अलङ्कारः अर्थालङ्कारः नास्ति। अनन्तरं वृत्तम् उपजातिवृत्तम् अत्र पश्यामः चेत् प्रथमपादौ निशम्य नि ह्रस्व इति कारणात् लघुसंज्ञां प्राप्नोति इति कारणात् उपेन्द्रवज्र। अनन्तरं द्वितीयपादे प्रथमाक्षरं मा ह्रस्वः इति कारणात् लघुसंज्ञां प्राप्नोति इति कारणात् द्वितीयपादः अपि उपेन्द्रवज्र। अनन्तरं देन्वा दे दीर्घः अतः गुरुसंज्ञां प्राप्नोति इति कारणात् इन्द्रवज्र। अनन्तरं चतुर्थपादे निरीक्ष्य नि ह्रस्वः परे किमपि संयुक्ताक्षरं नास्ति इति कारणात् लघुसंज्ञा एव। अतः लघुसंज्ञा इति कारणात् अत्र उपेन्द्रवज्र। अतः उपेन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र मिश्रणम् इति कारणात् उपजातिः। अत्र किमपि सन्देहः चेत् पृच्छतु, नो चेत् वयम् अग्रिमश्लोकं पठामः। अहं श्लोकं पठामि। सेयं स्वदेहार्पणनिष्क्रियेण न्याया मया मोचयितुं भवतः न वारणास्यात् विहता तवैवं भवेदलुप्तश्च मुने क्रियार्थः। पुनः अहं पठामि। सेयं स्वदेहार्पणनिष्क्रियेण न्याया मया मोचयितुं भवतः न पारणास्यात् विहता तवैवं भवेदलुप्तश्च मुने क्रियार्थः। अत्र सन्धिविच्छेदं कुर्मः चेत् सा इयं स्वदेह अर्पणनिष्क्रियेण समस्तपदं
न्याय मया मोचयितुं भवतः न पारणा स्यात् विगता तव एवं भवेत् अलुप्तः च मुनेः क्रियार्थः क्रियार्थः समस्तपदम् अलुप्तः समस्तपदं नैव तत्पुरुष अस्तु अत्र सन्धि पश्यामः चेत् सेयं सा इयं सेयम् अत्र गुणसन्धि स्वदेह अर्पण स्वदेहार्पण सवर्ण दीर्घसन्धि न पारणा स्यात् विहता स्यात् तकारस्य स्थाने दकारादेशः जस्त्वं जातं स्याद् विहता तवैवं तव एवं अत्र वृद्धिसन्धि अनन्तरं भवेत् अलुप्तः जस्त्वसन्धि तकारास्थाने दकारः अनन्तरं मुने क्रिया अत्र जिह्वामूलीयः विसर्गः परे ककारः अस्ति इति कारणात् अत्र विसर्ग यद्यपि विसर्ग इति लिखितम् उच्चारणं जिह्वामूलीयः क्रियार्थः अत्र सवर्णदीर्घसन्धिः अस्तु अत्र कविः किं वर्णयति इति पश्यामः किमपि सन्देहः अस्ति वा மகோதய சேயம் நகாரத்துல முடியறதுனால அது வந்து அனுஸ்வார சந்தி இல்லையா सा इयं सेयम् अत्र अनुस्वारसन्धि अस्ति आम् सेयम् अत्र अनुस्वारसन्धि अस्ति उत्तमम् अनुस्वारसन्धि अस्ति धन्यवादः अन्य किमपि मोचयितुं तत्रापि अनुस्वारसन्धि अस्ति अनुस्वारसन्धि सामान्यतया बहवः भवन्ति प्रति श्लोके अनुस्वारसन्धिः भवति एव अस्तु इदानीं कविः किं वर्णयति इति पश्यामः अत्र पूर्वस्मिन् श्लोके नृपतिः उवाच इति उक्तमस्ति अस्मिन् श्लोके नृपतिः किं उवाच सः दिलीपः किम् उक्तवान् इति अस्मिन् श्लोके कविः वर्णयति भवतः इदानीं तद् तसिल् प्रत्ययः भवतः गृहतः तादृशं गृहतः भवान् इदानीं धेनुः आक्रमणं कुर्वन् अस्ति मया मोचयितुं एषा न्याय योग्या अस्ति सा नन्दिनी कथम् अहं करोमि इदानीं यद् भवतः स्वाधीने अस्ति एषा धेनुः अनन्तरं भवान् शिवेन नियुक्तः शिवकिङ्करः भवान् भवतः पक्षे यदस्ति तत्सर्वं भवान् उक्तवान् एव किन्तु इदानीं मम विषयं मम चिन्तनं वदामि मया किं चिन्तितम् इति अहं वदामि एषा धेनुः सामान्या न भवतः आक्रमणात् एषा त्यक्तव्या एव मोचयितुं न्याय योग्या एव मया मोचयितुम् अहं तां मोचयामि कथम् इत्युक्ते स्वदेह अर्पणनिष्क्रियेण एक बार्टर् इदानीं बार्टर् करोति दिलीपः सिंहेन सह अरे मम शरीरं स्वीकरोतु अनन्तरं तां त्यजतु अतः भवतः भोजनम् आवश्यकं पारणा अस्ति कारणं भवान् मृगाय बहिः न गच्छति सर्वदा अत्रैव तिष्ठति वृक्षस्य रक्षणार्थं यः कोऽपि प्राणी अत्र आगच्छति चेत् भवान् तं गृहीत्वा खादति बुभुक्षा निवारणार्थं तदपि
शिवेन उक्तं भवतु इदानीं धेनुः रक्षणीया अहं मम शरीरं ददामि मां खादतु धेनुं त्यजतु तेन कारणेन अन्येकमपि भवति भवतः पारणा नष्टा न भवति तमिळ् भाषायां वदति किल पारणे एकादशी भवति वयं व्रतम् आचरामः किमपि न खादामः द्वादशी दिने वयं यदा भोजनं कुर्मः तस्य अन्य नाम अस्ति पारणे इति तमिळ् भाषायां वदति पारणा एव पारणे माला मालै सीता सीतै अत्र संस्कृतपदस्य आकारान्तः भवति चेत् तस्य परिवर्तनं तमिळ् भाषायाम् ऐ इति भवति पारणै तदेव बहु परिचितं पारणा इति यद्यपि भोजनम् इति अर्थे भवति अत्र केवलं भोजनम् इति न एक उपवासः तदपि एक विधिकारणात् किमपि उपवासः व्रतकारणात् एक उपवासः तस्य शमनं कर्तुं भोजनं तदेव पारणा यथा भवान् इदानीं बुभुक्षितः अस्ति कारणं भवतः एकं व्रतम् अस्ति अन्यत्र अहं मृगार्थं न गच्छामि अत्र कोऽपि मृगः आगच्छति तमेव अहं मारयित्वा खादामि इति भवतः व्रतम् अस्ति अतः भवतः पारणा इदानीं बुभुक्षा अस्ति भोजनम् आवश्यकम् अहं मम शरीरं ददामि भवान् खादतु तेन कारणेन भवतः पारणा नष्टा न भवति भोजनं मिलति एव अनन्तरं मुनेः क्रियार्थः इदानीम् एषा धेनुः मुनेः धेनुः वशिष्ठस्य धेनुः वशिष्ठे किमर्थं नन्दिनीं पालयति इत्युक्ते तस्य होमकार्यार्थम् एषा क्षीरं ददाति अन्य सर्वं ददाति बहु मुख्य अंगं स्वीकरोति एषा धेनु अतः तस्य ऋषेः क्रियार्थः अतः साधनं होमसाधनं एषा अतः सा अपि विमुक्ता भवति चेत् गुरोः कार्यं तस्य होमकार्यं नष्टा न भवति नष्टं न भवति इति दिलीपः अत्र वदति दिलीप सिंहं प्रति एतदेव उक्तवान् भवतः बुभुक्षा अस्ति तस्य निवारणं भवितव्यमेव अन्येकः विषयः एषा धेनुः सामान्या न एषा ऋषेः धेनुः अनन्तरं एषा ऋषेः होमकार्यार्थं तस्याः आवश्यकता अस्ति तृतीयविषयः भवतः पारणा नष्टा न भवति अथवा भोजनं न मिलति इति अर्थः न अहं मम शरीरं दास्यामि मां खादतु एतां धेनुं त्यजतु तदपि भवान् पूर्वम् उक्तवान् एतद् उचितं नास्ति भवान् एकधेनुनिमित्तं स्वस्य देहं ददाति प्राणं ददाति भवान् सुरक्षितः भवति चेत् प्रजानां पालनं भवति पिता एव भवन्तं ये पश्यन्ति भवतः प्रजाः ये सर्वम् उक्तवान् किल अतः ये सर्वं निराकृत्य अत्र दिलीपः उक्तवान् एषा धेनुः न्याया योग्या अस्ति मम अत्र निष्क्रिय इत्युक्ते अत्र बार्टर् स्वदेह अर्पण निष्क्रियेण बार्टरिंग my body to her body तस् युक्तः अस्ति एषा योग्या अस्ति तन्निमित्तम् अहं परिवर्तनं कर्तुं भवान् अनुग्रहं करोतु इति पुनः दिलीपः वदति अस्तु इदानीम् अत्र पुस्तके दत्तं अन्वयविषये वयं पठामः सा इयं
स्वदेहार्पणनिष्क्रयेण मया भवतः मोचयितुं न्याय्या अस्ति। न्याय्या इत्युक्ते योग्या अस्ति, तस्याः योग्यता अस्ति। एवं तव पारणा विगता न स्यात्। विगता इत्युक्ते नष्टा। एवं तव पारणा विगता न स्यात्। मुनेः क्रियार्थः क्रियासाधनं च अलुप्तः भवेत्, न नष्टः भवेत्। अलुप्तः इत्युक्ते न नष्टः, लुप्तः इत्युक्ते नष्टः, अलुप्तः अत्र नै। अस्तु, प्रतिपदार्थः निष्क्रयः। क्रयः निष्क्रयः अत्र बार्टर्। मम शरीरम् अनन्तरं धेनोः शरीरम् एक्स्चेञ्ज् कुर्मः इति सः वदति। अतः एक बार्टर् एक्स्चेञ्ज् एव निष्क्रयः। अत्र रूप्यकाणां परिवर्तनं न भवति। न्याय्या, योग्या, युक्ता, डिसर्व्स्। न्यायात् अनपेत। न्याय यत् तद्धित पदं, यत् एक तद्धित प्रत्ययः न्याय्या, द्विवारं यकारः श्रूयते। न्यायात्, अतः न्याय अनन्तरं तद् प्रातिपदिकं परे यत् तद्धित प्रत्ययः, अत्र यकारद्वयं भवति। न्याय्या। अनपेत इत्युक्ते नाट् ट्रान्स्ग्रेसिङ्ग् इति अर्थे भवति। न्यायात् नाट् ट्रान्स्ग्रेसिङ्ग्, इट्स् एस् पर् न्यायम् इति अर्थे भवति। मोचयितुं, विमोचयितुं, टु रिलीस्, अत्र रक्षितुम् इति अर्थे। यदा तस्याः मोचनं भवति सा नन्दिनी रक्षिता भवति। अत्र मुच् धातु, निच् अण्ड् तुम् अपि अस्ति। मोचयितुं कासेट्, कास् इति कारणात् निच्, मोचयितुं। भवतः, भवत् तसिल्, तसिल् इति पञ्चम्यर्थे तसिल् प्रत्ययः, तद्धित प्रत्ययः, तद् बहु परिचयः। कुतः, किं प्लस् तसिल् एव कुतः भवति। कुतः, नगरतः, तसिल् तस् इति वदामः। तः इति श्रूयते, नगरतः, ग्रामतः, भवतः, मत्तः, कुतः, किंतः, कुतः, सर्वं तस्य रूपं तः इति भवति, तसिल् प्रत्ययः। पारणा, उपवासात् परं स्वीक्रियमाणं भोजनं पारणा स्यात्। अस् धातोः विधिलिङ्ग्, प्रथमपुरुष एकवचनं। विगता, नष्टा। वि हन् युक्त, युक्तपदं स्त्रीलिङ्गे इति कारणात् अत्र विहता ताप् योजयित्वा। विहन् युक्त, विहत, विहता, स्त्रीलिङ्गे इति कारणात् विहता। क्रियार्थः मुनेः होमसाधनं नन्दिनी। अलुप्तः, अविगतः, पूर्वमपि विगता, विगता इति नष्टः, विगत इति नष्ट, अविगतः अनष्टः, न नष्टः, अनष्टः। भवेत्, भू धातुः विधिलिङ्ग् प्रथमपुरुष एकवचनं भवेत्। अस्तु, अत्र किमपि सन्देहः अस्ति वा? किमपि पदविषये ज्ञानम् आवश्यकम्, अर्थं न अवगतम् इति अस्ति चेत् कृपया पृच्छतु। अत्र तात्पर्यं पुस्तके दत्तमस्ति, तद् अहम् एकवारं पठामि। हे सिंह, अहं मम शरीरं समर्पयामि, त्वं माम् आहाररूपेण स्वीकुरु। इमां धेनुं परित्यज। यद्येवं भवति तर्हि त्वया आहारः अपि लब्धः भवेत्, मुनेः होमसाधनं धेनुः अपि रक्षिता भवेत्। अतः मां स्वीकृत्य गां धेनुं परित्यज इति दिलीपः सिंहम् उक्तवान्। मम पुस्तके एक दोषः अस्ति इति दिलीपः धेनुम् उक्तवान् इति उट्टङ्कनं कृतम् अस्ति मम पुस्तके। इदानीं परिष्कृतं स्यात्, आङ्ग्लपुस्तके तादृशम् अस्ति। अत्र सिंहम् उक्तवान्,
दिलीपः सिंहम् उक्तवान्, दिलीपः उक्तवान् सिंहं प्रति उक्तवान्, सिंहम् उद्दिश्य उक्तवान् इति अर्थे। अस्तु, अन्वे रचनां पश्यामः। अत्र भवति इति एक क्रियापदम् अध्याहृतं। कः अथवा अत्र स्त्रीलिङ्ग धेनु इति कारणात् का भवति, इयं भवति। कीदृशी इयं, सा इयम्। अत्र पश्यतु, एक प्रणौन् द्वयं एवं संस्कृते भवति। सा इयं, अनन्तरं सः, सर्वं वयं पूर्वमपि दृष्टवन्तः। अयं, ये सर्वं भवति। संस्कृतभाषायाः वैशिष्ट्यं सर्वनामपदद्वयं मिलित्वा गच्छति। सा इयं, कीदृशी इयं, सा ह्यं, पुनः कीदृशी, न्याय्या योग्या, किं कर्तुं, मोचयितुं, कस्मात् मोचयितुं, भवतः, केन मोचयितुं, मया, पुनः केन मोचयितुं, स्वदेहार्पणनिष्क्रियेण, न स्यात्, न भवेत्। का न स्यात्, पारणा न स्यात्, कीदृशी न स्यात्, विघता न स्यात्। कस्य पारणा, तव पारणा, कथं न स्यात्, एवं न स्यात्। भवतः पारणा नष्टा न स्यात् इति अर्थे। भवेत्, बहुवाक्यानि सन्ति अत्र, अतः एव ईदृशं भवति। भवेत्, कः भवेत्, क्रियार्थः भवेत्। कस्य क्रियार्थः, मुनेः क्रियार्थः भवेत्। कीदृशः भवेत्, अलुप्तः भवेत्, न नष्टः, अनष्टः भवेत्। क्रियार्थः, मुनेः क्रियार्थः अनष्टः भवेत्। अनन्तरं भवतः पारणा अपि विहता न भवेत्। अनन्तरं इयं वेणुः अपि रक्षिता भवेत् मम देहार्पणेन इति वाक्यानि भवन्ति। अत्र किमपि सन्देहः अस्ति वा? सर्वं ईदृशं प्रश्नं पृष्ट्वा तदनन्तरं वयं एतद् वाक्यरीत्या वयं पदानि क्रमेण स्थापयितुं शक्नुमः, तदेव अन्वयः। अस्तु, इदानीं पदविश्लेषणं। सा, तद् शब्दः स्त्रीलिङ्गे प्रथमाविभक्ति एकवचनं, दकारान्तः तद् शब्दः। मकारान्तः इयम्, इदं इदं शब्दः शब्दः स्त्रीलिङ्गे। प्रथमाविभक्ति एकवचनं। स्वदेहार्पणनिष्क्रियेण, स्वदेहार्पणनिष्क्रिय इति अकारान्तः पुल्लिङ्गः। तृतीयविभक्ति स्वदेहार्पणनिष्क्रिय इति शब्दः। अनन्तरं न्याय, आकारान्तः स्त्रीलिङ्गः, न्याय शब्दः। प्रथमाविभक्ति एकवचनं। मोचयितुं, तद् पूर्वं मया अपि अस्ति। मया, अस्मत् शब्दः। दकारान्तः अस्मत् शब्दः त्रिषु लिङ्गेषु समानकः, समानार्थः। तृतीयविभक्ति एकवचनं। मोचयितुम् अव्ययं, तुमुन्, मुच्चु धातु, मुच्चु प्लस् तुमुन्। अनन्तरम् अन्ये एक भवतः तसुल् प्रत्ययः, तदपि अव्ययं। भवत् प्लस् तस् प्रत्ययः, तसुल् प्रत्ययः, तः इति भवति। भवतः, ग्रामतः, कुतः, सर्वं। अनन्तरं न अव्ययं। पारणा, आकारान्त स्त्रीलिङ्ग पारणा शब्दः। प्रथमाविभक्ति एकवचनं। स्यात्, अस् धातोः विधिलिङ्गः, परस्मैपदी, प्रथमपुरुषे एकवचनं, स्यात्। विहता, आकारान्तः स्त्रीलिङ्गः, प्रथमाविभक्ति एकवचनं, विहता। तव, युष्मशब्दः, दकारान्तः युष्मशब्दः त्रिषु लिङ्गेषु समानार्थः।
त्रिषु लिङ्गेषु समानः षष्ठी विभक्ति एकवचनम् एवम् अव्ययम् अनन्तरं भवेत् विधिलिङ्गः भू धातोः विधिलिङ्ग परस्मैपदी प्रथमपुरुषे एकवचनम् अलुप्तः अलुप्तशब्दः अकारान्तः अलुप्तशब्दः पुल्लिङ्गः प्रथमविभक्ति एकवचनम् अनन्तरं च अव्ययम् मुनेः मुनिशब्दः इकारान्तः पुल्लिङ्गः मुनिशब्दः षष्ठी विभक्ति एकवचनम् क्रियार्थः क्रियार्थशब्दः अकारान्तः पुल्लिङ्गः क्रियार्थशब्दः प्रथमा विभक्ति एकवचनम् अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु अत्र समासं पश्यामः स्वदेहार्पणनिष्क्रियेण स्वस्य देवः देहः स्वस्य देहः स्वदेहः षष्ठी तत्पुरुषः स्वदेहस्य अर्पणं स्वदेहार्पणं पुनः षष्ठी तत्पुरुषः स्वदेहार्पणमेव निष्क्रियः अवधारणा पूर्वपद कर्मधारयः स्वदेहार्पणमेव निष्क्रियः स्वदेहार्पण निष्क्रियः कर्मधारयः अवधारणा पूर्वपद कर्मधारयः स्वदेहार्पण निष्क्रियः तेन कारणम् अत्र तृतीया विभक्ति एकवचनं सूचयितुं तेन इति लिखामः अतः स्वदेहार्पण निष्क्रियेण इति रूपं मिलति क्रियार्थः क्रियायाः अर्थः क्रियार्थः षष्ठी तत्पुरुषः अलुप्तः न लुप्तः अलुप्तः नै तत्पुरुषः अत्र किमपि सन्देहः अस्ति वा अर्थालङ्कारः नास्ति वृत्तम् उपजाति अत्र सेयं प्रथमपादे प्रथम अक्षरं ते दीर्घ इति कारणात् गुरुसंज्ञां प्राप्नोति अतः प्रथमपादः इन्द्रवज्र अनन्तरं न्याय न्या दीर्घः इति कारणात् गुरुसंज्ञां प्राप्नोति इन्द्रवज्र न पारण न ह्रस्वः इति कारणात् लघुसंज्ञां प्राप्नोति अतः उपेन्द्रवज्र भवेत् लुप्तच्च ब ह्रस्वः अतः लघुसंज्ञां प्राप्नोति इति कारणात् चतुर्थपादः उपेन्द्रवज्र अतः इन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र उपेन्द्रवज्र अत्र मिश्रणं जातम् अतः वृत्तम् उपजाति वृत्तम् अत्र किमपि सन्देहः अस्ति वा अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयं समापयामः अत्र एव शान्तिमन्त्रं वदामः वा अस्तु महोदय सन्देहः अस्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ॐ